श्रीहरिवायुस्तुतिः अथ नरसिंहनकस्तुतिः पान्त्वस्मान् पुरोहूतवैरी बलवन्मातङ्गमाध्यत्कटा कुम्भोच्चाद्रिविपाटनादिकपटो प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवाश्यप्रततसुनकरादारितारातिदूर प्रध्वस्तद्वान्तशान्तप्रविततमनसा भावितानाकिरुन्दैः लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समं पश्याम्युत्तमवस्तु दूरतरतो आस्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् सद्योतोपमविस्फुलिङ्गपचिता ब्रह्मेश शक्रोत्कराः। अथ श्रीहरिवायुस्तुतिः श्रीमद्विष्णङ्घ्रिनिष्ठाति गुणगुरुतम श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वल जल जल सत्पांसवोऽस्मान् पुनन्तु वाचामित्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मित श्रीधवलितकुबा प्रेमभारं बभार उत्कण्ठा कुण्ठकोराल जवविदिता जस्रसेवानुरुद्ध प्राज्ञात्मज्ञानदूतान्ततमसमनोमवलि रत्नावलीनां भक्तुद्रेकावगाढ प्रकटनसकटात्कारसङ्गृह्यमाण प्रान्तप्रग्राङ्घ्रिपीठोत्थितकनकरज पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधि प्रतिहति विरह प्रापकाणां गुणानां मग्राणार्पकाणां चिरमुदितचिदानन्द सन्दोहदानाम् एतेषामेषदोष प्रमुषितमनसां द्वेषिणां दूषकाणां दैत्यानामार्तिमन्धे तमसि विदधतां संस्तवे नास्मि शक्तः अश्राविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्रद्युमणिपणिवयोनायकाद्यैर्याद्य मध्वाक्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारम् पातारं पारमेष्टं पदमपविपदः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डां निजरुचिनिकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजयोभ्युदतजनकराबाङ्कदाढ्यप्रकाण्डे वीर्योद्धार्यां गदग्रामयमेव सुमतीं वायुदेवो विदद्य ददात्मज्ञाननेता इति वरमहितो भो विभूषा मणिर्मे संसारोत्तापनित्योपशमदसदय स्नेहहासा बपूर प्रोद्यद्विद्यानवद्यद्वितिमणिकिरणश्रेणिसम्पूरिता च श्रीवत्साङ्कादिवासोचिततरसरलः श्रीमदानन्दतीर्थ क्षीराम्भोधिर्विबिन्दाद्वदनपिबतं भूरिमे भूतिहेतुः मूर्धन्येषुञ्जलिर्मे दृढतरमिहते बध्यते बन्धपाश चैत्रे दात्रे सुखानां भजति भुवि भविष्यद्विदात्रे द्विभर्त्रे अत्यन्तं सन्ततं तं प्रदिशपदयुगे हन्त सन्तापवाचा मस्माकं भक्तिमेकां भगवतौ ते माधवस्यातवायोः सा प्रोष्णा विशुशुभ्रा प्रभमभयनभो भूरिभुभृद्विभूतिर्प्राजिष्णुर्भ्रूर्भूणां भवनविभो वेदि बभ्रे बभूवे येन भ्रू विप्रमस्ते प्रमयतु सुभृशं बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभाषस्त्विति भयमपि भूर्भोक्षितो मायि भिक्षून् हेमुं भावं भजन्ते सुरमुखसुजनाराधितं ते तृतीयं भासन्ते भासुरैस्ते सहचरचरतैश्चामरैश्चारुवेशाः वैकुण्ठे कण्ठलग्नस्थिरशशिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचपरसुलभाश्लेषसम्मोदसान्द्राः आनन्दान् मन्दमन्दा ददति मरुतः कुन्दमन्दारनन्द्या वर्तामोदान् ददाना मृदुपदमुदितोद्गीतकैः सुन्दरीणां वृन्दैरावन्द्यमुक्तेन्द्व हिमकुमदनाहीन्द्रदेवेन्द्रचैवे मौकुन्दे मन्दिरस्मिन् व्रतमुदयन्मोदीनां देवदेव उत्तप्ता त्युत्कटत्युत्प्रकटकटकटद्वानसङ्घट्टनोद्य द्विद्विद्व्यूढस्फुलिङ्गप्रकरविकिरणोत्पातिते बाधिताङ्गान् उद्गाढं पात्यमाना तमसि ततैतः किङ्करैः पङ्किरेते पङ्क्तिर्ग्रावणां गरिम्णा ग्लपयति हि भवद्वेषिणो विद्वदाद्य अस्मिन्नस्मद्गुरूणां हरिचरणचिरध्यानसन्मङ्गलानां
युष्माकं पार्श्वभूमिं धृतर्णर्णिकः स्वर्गिसेव्यां प्रपन्नः यस्तो दास्ते स आस्तेति भवमसुलभक्लेशनिर्मोकमस्त प्रायानन्दं कथं चिन्न वसति सततं पञ्चकष्टेति कष्टे क्षित्क्षमान् रुक्षरक्षोरथकरनकर शून्यवीक्षोभिताक्षा नामग्नानन्दकूपे क्षुरमुखमकरैः पक्षिभिर्वीक्षताङ्गान् ऊयाशृङ्गोत्रविष्टा कृमिकुलकलिले तत्क्षणाक्षिप्तशक्त्या दस्त्रव्रातार्दितान् त्वद्विषोपजयते वज्रकल्पाजलूकाः मातर्मे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामीन् सर्वान्तरात्मन्न जरजरैतर्जन्म मृत्यामयानाम् गोविन्दे देहि भक्तिं भवति च भगवन्नुर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणभृतीं शाश्वतीमासुदेव विष्णोरत्युत्तमत्वादखिलगुणगणैस्तत्र भक्तिं गरिष्ठां संसृष्टे श्रीधराभ्यां ममत परिवारात्मना सेवकेषु यः सन्दत्ते विरिञ्च श्वसन वेगपानन्तरुद्रेन्द्रपूर्वे स्वाध्यायं स्तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्त्वं तत्त्वज्ञानमुक्तिभाजः सुखैषिः गुरो योग्यता तारतम्य दादत्से मिश्रबुद्धिं श्रीदिवनरय भूगोचरान् नित्यबद्धान् तामिश्रान्दादिकाख्ये तमसि सुबहुलं दुःखयस्यन्यताज्ञान् विष्णोराज्ञाभिरिक्तं श्रुतिशतमितिहासादिचाकर्णयामः वन्देऽहं तं हनुमान् इति महितमहापौरुषो बाहुशाली ख्यातस्तेऽग्रवतारः सहितैः बहु ब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वान् हरारहितं निर्दहन् देहबाजां मम्हो मोहापहो यस्प्रैतिमतिं भक्तिमद्याभिरामे प्राक्पञ्चाशत्सहस्रैर्व्यवहितममितं योजनैः पर्वतं तं यावत् सञ्जीवनाद्यौषधनिधिमधिकप्राणलङ्कामनैषीः अद्राक्षेदुत्पतन्तं ततौत गिरिमुत्पाटयन्तं गृहीत्वा यान्तं खे राघवाङ्ग्रौ प्रणतमपि तदैकक्षणे त्वां हीलोकः क्षिप्तः पश्चात् सलीलं शतमतलमते योजनानां स उच्च स्थावद्विस्तारवाञ्चाभिपललवैव व्यग्रबुद्ध्या त्वयातः स्वस्वस्थानस्थितातिस्थिरशकलशिलाजालसंश्लेषनष्ट चेदाङ्कः प्रागिवाद्भूत्कपिवरवपुषस्ते नमः कौशलाय दृष्ट्वा दृष्टादिपोरः स्फुटितकनकसद्वर्मगृष्टास्तिकूटं निष्ठिष्टं हाटकाद्रि प्रकटतटतटकातिशङ्को जनोऽभूत् येनाजौ रावणारी प्रेणटनपटोर्मृष्टिरिष्टं प्रदेष्टुं किं नेष्टे वेशतेष्टा पदकटकतिकोटिभामृष्टकाष्ठः देव्या देशप्रणीति द्रुहिणहरवरावद्यरक्षो विघाता द्याशेव्यो दद्दयार्द्रा स भजमक्रुद्रामनामा मुकुन्दः निष्प्रापे पारमेष्टे करतलमतलं मूर्ध्निविन्यश्च धन्यं तन्वन् भूयः प्रभुतप्रणयविकसिताब्जक्षणस्त्वेक्ष्यमाणः जघ्ने निघ्नेन विघ्नो बहुलबलबकध्वंसनाद्येन शोचद् विप्रानुक्रोशपाशैर्षविधृति सुखस्यैकचक्राजनानां तस्मै ते देवकूर्मः कुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दूर्मतीनां प्रथमं तचयो नर्मणा निर्ममाथ निर्मृद्यन्यत्ययत्नं विजरवरजरासन्दकायास्ति सन्धिन् युद्धे त्वं स्वद्वरे वा पशुमिव दमयन् विष्णुपक्षद्विलीशं यावत् प्रत्यक्षभूतं निखिलमकभुजं तर्पयामाशितासौ तावत्यायोजितृप्त्या किमोद भगवन् राजसूयाश्वमेधे श्वेलाक्षीणाट्टहासं तवर्णमरीहन्वद्गदोद्दामबाहो बहुवक्षभिन्ननीकक्षपणस्वनिपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं च कर्ता स्वयमयमतसं वक्तमानन्दतीर्थ श्रीमन्नामन् समर्थस्तमपि वयोः पादपद्मं प्रपद्ये दृह्यन्तीं हृद्रोहं मां द्रुतमनिलपराद्रावयन्तीव विद्या निद्रां विद्राव्य सद्यो रचनपटमता पाद्यविद्या समुद्र वाग्देवी सा सुविद्या द्रविडविदिता द्रौपदी रुद्रपत्न्या द्योदृक्ता द्रागभद्राद्रहितदयिता पूर्वभीमाद्ययाते याभ्यां शुश्रूषराशिः कुरुकुलजनने क्षत्रविप्रोदिताभ्यां ब्रह्माभ्यां बृंहिताभ्यां चितिशकोपशा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषाद्विवचनविषयाभ्यामुपाभ्याममुभ्यां तुभ्यं च क्षेमतेभ्यः सरसिजविलसल्लोचनेभ्यो नमोऽस्तु
गच्छन् सौगन्धिकार्थं पतिसहनुमतः पुच्छमच्चस्य भीमः प्रोद्धर्तुं नाशकत्स तमुरोपशा भीषयामास चेति पूर्णज्ञानौजसोस्ते गुरुतमपुषोः श्रीमदानन्दतीर्थ क्रीडामात्रं तदेतत्प्रमदसुधियां मोहकद्वेषभाजाम् बहुभिः कोटिरटीकः कुटिलकुटुमतीरुत्कटाटोपकोपान् द्राक्ष त्वं सत्वरत्वाचरणजगदया पोतयामाशितारिन् उन्मत्या तत्यमित्यात्ववचनवचनानुत्पतस्तान् तथान्यान् प्रायच्छः स्वप्रियायै प्रेतमकुसुमं प्राण तस्मै नमस्ते देहादुत्क्रामितानामधिपतिरचतामक्रमाद्वक्रबुद्धिः क्रुद्धः क्रोधैकवश्यः क्रिमिरिव मणिमान् निष्कृति निष्क्रियार्थम् चक्रे भूचक्रमेत्य क्रकचमिव शतां चेतसः कष्टशास्त्रं दुस्तर्कं चक्रपाणिर्गुणगणविरहं जीवितां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपयपुनरैरादृतो नैर्विसृष्टो ब्रह्माहं निर्गुणोऽहं विततमिदमिति हेशपाषण्डवादः तद्युत्याभासजालप्रसरविशतरुद्दाह दक्षप्रमाण ज्वालामाराधरोऽग्निः पवनविजेते देवतारस्तृतीयः आक्रोशन्तो निराशा भयभरविवश श्वासयश्चिन्नदर्पा वाशन्तो देशनाशस्तुतिपथकुदीयां नाशमाशादशाशु धावन्तो श्लीलशीला विततचपतशा पाशिवाः शान्तशौर्या त्वद्वाक्या सिंहनादे सपदि तदृशिरे मायि गोमायवस्ते त्रिष्वप्येवावतारेश्वरी बिरपगुणं हिंसितो निर्विकारः सर्वज्ञः सर्वशक्तिः सकलगुणगणा पूर्णरूपप्रगल्भः स्वच्छः स्वच्छन्दमृत्युः सुखैष सुजनं देवकिं चित्रमत्र त्राता यस्य त्रिधामा जगदतवशकं किङ्कराः शङ्कराद्याः उद्यन्मन्दस्मितश्रीमृदुमधुमधुरालापपीयूषधारा पूराशैकोपशान्ता सुखसजनमनोलोचना पीयमानम् संद्रक्षे सुन्दरं सन्दुहदेह महदानन्दमानन्दतीर्थ श्रीमद्वक्त्रेन्दुबिम्बं दुर्तनुदुतं नित्यदाहं कदा नु प्राचीनाचीर्णपुण्योच्चय चतुरतराचारतच्चारुचित्त न त्युच्छां रोचयन्तीं श्रुतिचितवचनां श्रावकां चोद्यचञ्चून् व्याख्यामुत्कातदुःखां चिरमुचितमहाचार्य चिन्तारतांस्ते चित्रां सच्चास्त्रकर्तश्चरणपरिचरां चिरावयास्मां च किञ्चित् पीठे रत्नोपक्लृप्ते रुचिररुचिमणि ज्योतिषा सन्निषण्णं ब्रह्माणं भाविनं त्वां ज्वलति निजपदे वैदिकाद्याहि विद्याः सेवन्ते मूर्तिमत्याः सुचरितचरितं भाति गन्धर्वगीतं प्रत्येकं देवसंसत्सपिता भगवन्नर्तितद्योवधूषु सानुक्रोशैरजस्रं जनिमृतिनिर्याद्वूर्विमालाविलेऽस्मिन् संसाराब्दौ निमग्नान् शरणमशरणानिच्छतो वीक्ष्य जन्तून् युष्माभिः प्रार्थितः सन् जलनिधिशयनः सत्यवत्या महर्षे अव्यक्तश्चिन्मात्रमूर्तिर्न खलु भगवतः प्राकृतो जातु देहः अस्तव्यस्तं समस्त श्रुतिगतमतमयी रत्नपूगं यतान्दै रर्तं लोकोपक्लृप्तै गुणगणनिलयः सूत्रयामास कृत्स्नम् योऽसौ व्यासाभिधानस्तमः महरहर्भक्ति तस्त्वत्प्रसादात् सद्यो विद्योपलब्धै गुरुतमम गुरुं देवदेवं नमामि आज्ञामनेर्धार्यां शिरसि परिसरद्रश्मिकोटीरकोटौ कृष्णश्चाक्लिष्टकर्मा तदनुसरणादर्तितो देवसङ्गैः भूमावागत्य भूमन्न सुकरमकरोर्ब्रह्मसूत्रस्य भाष्यं दुर्भाष्यं वेश्यदस्योर्मणिमत उदितं वेदसद्युक्तिभिस्त्वं भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेहे पारिव्राजादिराजा पुनरपि बदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यक् वितरति च भवान् भारतार्थप्रकाशं वन्दे तं त्वा सुपूर्णप्रमतिमनुदिना सेवितं देववृन्दैः वन्दे वन्दारुमीशे श्रियवतनीतं श्रीमदानन्दतीर्थं वन्दे मन्दाकिनी सत्सरितमलजलाशेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान् मोदयन्तम् सुब्रह्मण्यक्यसूरेः सुतैति सुभृशं केशवानन्दतीर्थ श्रीमत्पादाब्जभक्तः स्तुतिमत्कृत हरेर्वायुदेवस्य चास्य तत्पादार्चादरेण घृतितपतलसन्मालया द्वेतयाये सम्राज्ञामो नमन्ति प्रततन्ति गुणा मुक्तिमेते व्रजन्ति
पान्तस्मान् पुरोहूतवैरी बलवन्मातङ्गमाद्यत्कटा कुम्भोच्चाद्रिपाटनाधिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवाश्यप्रततसुनकरादारितारातिदूर प्रध्वस्तद्वान्तशान्तप्रविततमनसा भावितानाकिरुन्दैः लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समं पश्यामित्तमवस्तु दूरतरतो पास्तं रसो योत्तमः यद्रोषोत्करदक्षिणेत्रकुटिलप्रान्तोदिताग्निस्फुरत् कद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेशशक्रोत्कराः इति श्री त्रिविक्रमपण्डिताचार्यविरचिता श्रीहरिवायुस्तुतिः।